लङ्कायां शाङ्करी देवी कामाक्षी काञ्चिकापुरे प्रध्युम्ने शृङ्खला देवी चामुण्डी क्रौञ्चपट्टने अलम्पुरे जोगुलाम्बा श्रीशैले भ्रमराम्बिका कोल्हापुरे महालक्ष्मी मुहुर्ये एकवीरिका वीरिका उज्जयिन्यां महाकाळी पीटिक्यां पुरुहुतिका ओढ्यायां गिरिजा देवी मानिक्षा दक्ष हरिक्षेत्रे रूपा प्रयागे माधवेश्वरी ज्वालायाम् वैष्णवी देवी गया माङ्गल्य गौरिका वाराणस्याम् विशालाक्षी काश्मीरेषु सरस्वती अष्टादश सुपीठानि योगिनामपि दुर्लभम् सायङ्काले पटे नित्यम् सर्वशत्रुविनाशनम् सर्वरोगहरम् दिव्यम् सर्वसम्पत्करम् शुभम् इति अष्टादश शक्तिपीठस्तोत्रम्